श्रीगणेशाय नमः। अथ श्रीमद्भगवद्गीता पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम जय जय श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चदशः। अथ श्री पुरुषोत्तम कवचम्। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता शुशुवे सुतां यमुनेति च विख्यातां देवतां चेशुचिस्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां
तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवति देवं स्वीयं विज्ञातुमर्हति शाकलिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ती रमणं देवं ब्रह्मकल्पमनिनयत् ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा तस्यै प्रसन्नो भगवान् नवकञ्जमयीं सृजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रूपे दिव्यरूपे प्रविश्यताम् अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्त्ययनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रिया कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषैशस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्निवायुमहाभयैः मुच्यते वारिधौ मज्जन् त्रायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वाताशने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भोः दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्ययासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वरः वदान्यतां विधिः साक्षात् लावण्यान्मदनोपमः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्यात् बन्धं दिवौकसां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथं पूज्यते जगति मध्ये लोकानुग्रहकृत् भवेत् तस्य वाक् जायते वेत्ता भूतभव्यभवज्जुषां यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भगवल् लीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रीतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निषेभ्यः स्यान् महात्मनां हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासनः जितेन्द्रियो वाग्यतश्च पूर्वास्यः श्वासने स्थितः आचम्य प्राणानायम्य कृतरक्षः पठिततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु दधद्वेत्रम् अस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपीजनकान्तस्तु पायान्मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दः शरणं मेस्तु
तारुण्ये तरुणी प्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशः प्रपन्नं गिरिधारणः विपन्नं नन्दनन्दो मां सदा वज्रपुरन्दरः दिने कालिन्दिनीकान्तः रात्रौ श्रीराधिकेश्वरः सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः अग्रतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः। अथ श्री पुरुषोत्तम स्तोत्र। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री पुरुषोत्तम अष्टकम्। दिव्यभूषण हेमनिर्मित भूषितं तुलसी प्रियं ताहियाधर राजशेखर राजपूजित सुंदरम विश्ववंदित चक्रधारक घोषकारक वैभवं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जन रंजनं रथहासिनं नीलपर्वत नीलमाधव भक्ततारण दुर्लभं प्रेममिश्रित वारिशीतल चन्दनायित केशवं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारित कौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डप पूज्य पूजक रूपरूपिणमीश्वरं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादक गोपनायक क्षीरसागर सायिनं राघवं मधुसूदनं भज लक्ष्मणाग्रज धन्विनं शान्तिदायक बुद्धभास्वर जैन जीवन रक्षकं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्य जीवन यापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजित नेत्रमोहक नीरजानन मंजुलं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागर तीरमंदिर सज्जितं सुख संपदं पूर्णकारण कार्य घोषित भेदबोधित भक्तिदं
कूटवंचक चंचलाश्रित हारमंडित कौस्तुभम नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम् दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्कर दीप्तिधूपित देवमानव दुर्लभम् नंदिघोष विहार कारण पार्थसारथि भाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम् पाप पंकिल लोक दंडित नंद तारक चंचलम दास भाजन शोकनाशन खेद भेदन सौष्ठवम हे रमावर कृष्ण नागर जानकी चर निर्जरम नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। श्री पुरुषोत्तम देवार्पणमस्तु। अथ श्रीमद्भगवत गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चूर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम्
इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशः। अथ श्री पुरुषोत्तम कवचम्। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता शुशुवे सुतां यमुनेति च विख्यातां देवतां चेशुचिस्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवती देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ती रमणं देवं ब्रह्मकल्पमनिनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रूपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यैः हरिर्ययो विवस्वन्तमनुज्ञाप्य सागता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्त्ययनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रिया कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषैः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनि वायुमहाभयैः मुच्यते वारिधौ मज्जन् त्रायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वाताशने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भोः। दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्ययासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वरः वदान्यतां विधिः साक्षात् लावण्यान्मदनोपमः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्यात् बन्धं दिवौकसां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथं पूज्यते जगति मध्ये लोकानुग्रहकृत् भवेत्। तस्य वाक् जायते वेत्ता भूतभव्यभवज्जुषां यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति। हरिभक्तस्तु भगवल् लीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रीतिं समाप्नोति गुरुभक्तिं च विन्दति। ततः कृतार्थ एव स्यान् निषेभ्यः स्यान् महात्मनां हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासनः
जितेन्द्रियो वाग्यतश्च पूर्वास्यः श्वासने स्थितः आचम्य प्राणानायम्य कृतरक्षः पठित ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु दधत्वेत्रम् अस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपीजनकान्तस्तु पायान् मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दः शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशः प्रपन्नं गिरिधारणः विपन्नं नन्दनन्दो मां सदा वज्रपुरन्दरः दिने कालिन्दिनीकान्तः रात्रौ श्रीराधिकेश्वरः सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः अग्रतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः। अथ श्री पुरुषोत्तम स्तोत्र। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथं ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री पुरुषोत्तम अष्टकम्। दिव्यभूषण हेमनिर्मित भूषितं तुलसी प्रियं ताहियाधर राजशेखर राजपूजित सुंदरं विश्ववंदित चक्रधारक घोषकारक वैभवं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जन रंजनं रथहासिनं नीलपर्वत नीलमाधव भक्ततारण दुर्लभं प्रेममिश्रित वारिशीतल चन्दनायित केशवं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारित कौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डप पूज्य पूजक रूपरूपिणमीश्वरं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादक गोपनायक क्षीरसागर सायिनं
राघवं मधुसूदनं भज लक्ष्मणाग्रजधन्विनं शान्तिदायक बुद्धभास्वर जैन जीवन रक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्य जीवन यापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजित नेत्रमोहक नीरजानन मञ्जुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागर तीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारण कार्यघोषित भेदबोधित भक्तिदं कूटवञ्चक चञ्चलाश्रित हारमण्डित कौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्कर दीप्तिधूपित देवमानव दुर्लभं नन्दिघोष विहार कारण पार्थसारथि भाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पापपङ्किल लोकदण्डित नन्दतारक चञ्चलं दासभाजन शोकनाशन खेदभेदन सौष्ठवं हे रमावर कृष्णनागर जानकीचर निर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। श्री पुरुषोत्तम देवार्पणमस्तु। अथ श्रीमद्भगवत गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि
धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम जय जय श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशः। अथ श्री पुरुषोत्तम कवच। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता शुशुवे सुतां यमुनेति च विख्यातां देवतां चेशुचिस्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवती देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ती रमणं देवं ब्रह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रूपे दिव्यरूपे प्रविश्यताम् अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्त्ययनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्यः कामा मनोगताः पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रिया कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषैः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनि वायुमहाभयैः मुच्यते वारिधौ मज्जन् त्रायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वाताशने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भोः
दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्ययासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वरः वदान्यतां विधिः साक्षात् लावण्यान्मदनोपमः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्यात् बन्धं दिवौकसां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथं पूज्यते जगति मध्ये लोकानुग्रहकृत् भवेत् तस्य वाक् जायते वेत्ता भूतभव्यभवज्जुषां यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भगवल् लीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रीतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निषेभ्यः स्यान् महात्मनां हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासनः जितेन्द्रियो वाग्यतश्च पूर्वास्यः श्वासने स्थितः आचम्य प्राणानायम्य कृतरक्षः पठिततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु दधत्वेत्रम् अस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपीजनकान्तस्तु पायान् मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दः शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशः प्रपन्नं गिरिधारणः विपन्नं नन्दनन्दो मां सदा वज्रपुरन्दरः दिने कालिन्दिनीकान्तः रात्रौ श्रीराधिकेश्वरः सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः अग्रतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः अथ श्री पुरुषोत्तम स्तोत्र नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथं ईश्वरं सुखदं प्रभुं इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा अथ श्री पुरुषोत्तम अष्टकम् दिव्यभूषण हेमनिर्मित भूषितं तुलसी प्रियं ताहियाधर राजशेखर राजपूजित सुंदरम विश्ववंदित चक्रधारक
घोषकारक वैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जनरञ्जनं रथहासिनं नीलपर्वत नीलमाधव भक्ततारण दुर्लभम् प्रेममिश्रित वारिशीतल चन्दनायित केशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारित कौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभम् रत्नमण्डप पूज्य पूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादक गोपनायक क्षीरसागर सायिनं राघवं मधुसूदनं भज लक्ष्मणाग्रज धन्विनं शान्तिदायक बुद्धभास्वर जैन जीवन रक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्य जीवन यापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजित नेत्रमोहक नीरजानन मंजुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागर तीरमन्दिर सज्जितं सुखसम्पदं पूर्णकारण कार्यघोषित भेदबोधित भक्तिदं कूटवंचक चंचलाश्रित हारमण्डित कौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्कर दीप्तिधूपित देवमानव दुर्लभं नन्दिघोष विहार कारण पार्थसारथि भाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पापपङ्किल लोकदण्डित नन्दतारक चञ्चलं दासभाजन शोकनाशन खेदभेदन सौष्ठवं हे रमावर कृष्णनागर जानकीचर निर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम् श्री पुरुषोत्तम देवार्पणमस्तु। अथ श्रीमद्भगवत गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि
प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम जय जय श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशः। अथ श्री पुरुषोत्तम कवचम्। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता शुशुवे सुतां यमुनेति च विख्यातां देवतां चेषुचिस्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवती देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रेषु दारुणं ध्यायन्ती रमणं देवं ब्रह्मकल्पमनीनयत्। ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रूपे दिव्यरूपे प्रविश्यताम् अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सागता हरिणा सह इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः पुण्यं स्वस्त्ययनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्यः कामा मनोगताः
पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रिया कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि शत्रुभिश्च विषैः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वहनि वायुमहाभयैः मुच्यते वारिधौ मज्जन् त्रायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये महामारी भये चान्य भये वाताशने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भोः दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्ययासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वरः वदान्यतां विधिः साक्षात् लावण्यान्मदनोपमः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत् विपर्ययं च जगतां कुर्यात् बन्धं दिवौकसां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथं पूज्यते जगति मध्ये लोकानुग्रहकृत् भवेत् तस्य वाक् जायते वेत्ता भूतभव्यभवज्जुषां यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति हरिभक्तस्तु भगवल् लीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां दैन्यप्रीतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निषेभ्यः स्यान् महात्मनां हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासनः जितेन्द्रियो वाग्यतश्च पूर्वास्यः श्वासने स्थितः आचम्य प्राणानायम्य कृतरक्षः पठित् ततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं हृदयं गोपिकानाथो भालं मे जगदीश्वरः श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः नेत्रे पातु दधत्वेत्रम् अस्त्रं वेणुधरो हरिः मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु श्रीगोपीजनकान्तस्तु पायान् मध्यादिपादतः श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक् गोविन्दः शरणं मेस्तु तारुण्ये तरुणीप्रियः केशवः शरणं मेस्तु वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशः प्रपन्नं गिरिधारणः विपन्नं नन्दनन्दो मां सदा वज्रपुरन्दरः दिने कालिन्दिनीकान्तः रात्रौ श्रीराधिकेश्वरः सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः अग्रतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः अथ श्री पुरुषोत्तम स्तोत्र नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमाला विभूषितं पीतवस्त्रं चतुर्बाहुं
शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतेः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री पुरुषोत्तम अष्टकम्। दिव्यभूषण हेमनिर्मित भूषितं तुलसी प्रियं ताहियाधर राजशेखर राजपूजित सुंदरम विश्ववंदित चक्रधारक घोषकारक वैभवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जन रंजनं रथहासिनं नीलपर्वत नीलमाधव भक्ततारण दुर्लभं प्रेममिश्रित वारिशीतल चन्दनायित केशवं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारित कौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डप पूज्य पूजक रूपरूपिणमीश्वरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादक गोपनायक क्षीरसागर सायिनं राघवं मधुसूदनं भज लक्ष्मणाग्रज धन्विनं शान्तिदायक बुद्धभास्वर जैन जीवन रक्षकं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्य जीवन यापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजित नेत्रमोहक नीरजानन मंजुलं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागर तीरमन्दिर सज्जितं सुख संपदं पूर्णकारण कार्यघोषित भेदबोधित भक्तिदं कूटवंचक चंचलाश्रित हारमंडित कौस्तुभं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्कर दीप्तिधूपित देवमानव दुर्लभं नंदिघोष विहार कारण पार्थसारथि भाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं पाप पंकिल लोकदंडित नंदतारक चंचलं दास भाजन शोकनाशन खेद भेदन सौष्ठवं हे रमावर कृष्ण नागर जानकी चर निर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरं। श्री पुरुषोत्तम देवार्पणमस्तु। अथ श्रीमद्भगवद्गीता पंचदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके
न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसङ्गैर्गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयति सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओम जय जय श्रीमद्भगवद्गीता सूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योगो नाम पंचदशः। अथ श्री पुरुषोत्तम कवचम्। ऋषय ऊचुः अथ नाम्नां सहस्राख्यं वद स्तोत्रं महामुने यस्याभ्यसनतः सद्यः प्रीयते पुरुषोत्तमः। श्रीशाण्डिल्य उवाच पुराकृतयुगे देवः सविता शुशुवे सुतां यमुनेति च विख्यातां देवतां चेशुचिस्मतीं पप्रच्छ पितरं सा च कः परो वा परो यतः कथं प्राप्यो भवेदेश ततः प्राह पिता सुतां तपसा ब्रह्मणा पूर्वं जगत्सृष्टमिति श्रुतं तपसा भवती देवं स्वीयं विज्ञातुमर्हति। सा कलिन्दगिरिं प्राप्य तपश्चक्रे सुदारुणं ध्यायन्ती रमणं देवं ब्रह्मकल्पमनीनयत्
ततः प्रसन्नो भगवान् श्रीकृष्णो भक्तवत्सलः प्रादुर्भूय गिरौ तत्र वेणुनादं चकारसः। तस्य नादस्य हर्षेण द्रवीभूता ततो हि सा दिव्यरूपा ततो जाता जगतां पावनी परा। तस्यै प्रसन्नो भगवान् नवकञ्जमयीं स्रजं सारूप्यं च ददौ प्राह प्रिया भव सुभक्तितः। इदं नाम्नां सहस्रं मे पठयेन विबुध्यसे मम लोके सरिद्रूपे दिव्यरूपे प्रविश्यताम्। अस्मिश्च ते द्रवे कान्ते मज्जतां भुक्तिमुक्तयः भविष्यन्ति वशीभूता भक्तिर्मे न च त्वां विना। दत्त्वा सहस्रनामाख्यं स्तोत्रं सख्यै हरिर्ययो विवस्वन्तमनुज्ञाप्य सागता हरिणा सह। इदं स्तोत्रं मया लब्धं स्वयं तुष्टाद्विवस्वतः। पुण्यं स्वस्त्ययनं भव्यम् आयुष्यं हरिभक्तिदं पाठादस्य प्रजायन्ते पुण्याः कामा मनोगताः। पुत्राश्चापि प्रसूयन्ते विनीताश्चिरजीविनः भाग्यवन्तः सुकृतिनः पितृभक्ता हरिः प्रिया कान्ता भवन्ति सत्कान्ता दान्ताश्चापि पतिव्रताः। चतुर्दश महारत्न भोक्ता भवति पाठकृत् महारोगैर्विमुच्येत दारुणैर्बन्धनैरपि। शत्रुभिश्च विषैः शस्त्रैः कृत्याभिश्च ग्रहैरपि भूतैः प्रेतैश्च रक्षोभिर्वह्नि वायुमहाभयैः। मुच्यते वारिधौ मज्जन् त्रायते चापरान्नपि स्वचक्रे परचक्रे च सेनाक्षोभे प्रजाक्षये। महामारी भये चान्य भये वाताशने भये गतं राज्यं गतां लक्ष्मीं रुद्धां वा दारुणैर्जनैः। साम्राज्यलक्ष्मीमाप्नोति किमन्यत् कथयामि भोः। दारिद्र्यान्मुच्यते सोऽथ कुबेर इव जायते विद्ययासौ गिरीशः स्यात् सुरेषु त्रिदशेश्वरः। वदान्यतां विधिः साक्षात् लावण्यान्मदनोपमः महादेवान् वशे कुर्यात् भूतान्यपि वशे नयेत्। विपर्ययं च जगतां कुर्यात् बन्धं दिवौकसां लोकानां रञ्जनं कुर्यान् नारीणामपि मन्मथं। पूज्यते जगति मध्ये लोकानुग्रहकृद् भवेत्। तस्य वाक् जायते वेत्ता भूतभव्यभवज्जुषां यद्यदिच्छति तत्सर्वं करस्थं चैव पश्यति। हरिभक्तस्तु भगवल् लीलां पश्यति सर्वशः निजदोषान् परगुणान् हरिदासे महात्मनां। दैन्यप्रीतिं समाप्नोति गुरुभक्तिं च विन्दति ततः कृतार्थ एव स्यान् निषेभ्यः स्यान् महात्मनां। हस्तौ पादौ च प्रक्षाल्य शुचिः शुद्धात्मवासनः जितेन्द्रियो वाग्यतश्च पूर्वास्यः श्वासने स्थितः। आचम्य प्राणानायम्य कृतरक्षः पठिततः ध्यायन् भगवतो रूपं वाञ्छितार्थफलप्रदं। हृदयं गोपिकानाथो भालं मे जगदीश्वरः। श्रीकृष्णो मे शिखां पातु कवचं पातु गोपतिः। नेत्रे पातु दधत्वेत्रम् अस्त्रं वेणुधरो हरिः। मूर्धादिकण्ठपर्यन्तं श्रीकृष्णः सर्वदावतु कण्ठादिमध्यपर्यन्तं श्रीगोविन्दोऽपि रक्षतु। श्रीगोपीजनकान्तस्तु पायान् मध्यादिपादतः। श्रीमन्मुकुन्दचरणौ शरणं मेस्तु सर्वतः। श्रीकृष्णः शरणं मेस्तु बाल्ये बालस्वरूपधृक्। गोविन्दः शरणं मेस्तु तारुण्ये तरुणीप्रियः। केशवः शरणं मेस्तु
वार्धक्ये वृद्धवन्दितः आपन्नं गोकुलाधीशः प्रपन्नं गिरिधारणः विपन्नं नन्दनन्दो मां सदा वज्रपुरन्दरः दिने कालिन्दिनीकान्तः रात्रौ श्रीराधिकेश्वरः सन्ध्यासु सन्धिवेलासु श्रीमच्चन्द्रावलीप्रियः अग्रतो मे जगन्नाथः पृष्ठतो बदरीपतिः पार्श्वतो द्वारकानाथो रङ्गनाथस्तथा हरिः। अथ श्री पुरुषोत्तम स्तोत्र। नमस्ते भगवान् देव लोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् अजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणं सर्वज्ञं निर्गुणं शान्तं जगद्दातारमव्ययं सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरं हारकेयूरसंयुक्तं मुक्ताङ्गदधारिणं सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कूटस्थम् अचलं सूक्ष्मं ज्योतिरूपसनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृतिः परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधैः स्तोत्रैः प्रणामम् अकरोत्तदा। अथ श्री पुरुषोत्तम अष्टकम्। दिव्यभूषण हेम निर्मित भूषितं तुलसी प्रियं ताहियाधर राजशेखर राजपूजित सुंदरम विश्ववंदित चक्रधारक घोषकारक वैभवं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं गुण्डिचामखधारकं जन रंजनं रथहासिनं नीलपर्वत नीलमाधव भक्ततारण दुर्लभं प्रेममिश्रित वारिशीतल चन्दनायित केशवं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं दारुदैवत सर्वसुन्दर वेशकारित कौशलं श्रीमहाप्रभुरूपमोहक इन्दिराप्रियवल्लभं रत्नमण्डप पूज्य पूजक रूपरूपिणमीश्वरं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं वेणुवादक गोपनायक क्षीरसागर सायिनं राघवं मधुसूदनं भज लक्ष्मणाग्रज धन्विनं शान्तिदायक बुद्धभास्वर जैन जीवन रक्षकं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं भोगकारक अन्नखादक दिव्य जीवन यापिनं धर्मरक्षक दुष्टनाशक शिष्टपालनकारितं क्षेत्रपूजित नेत्रमोहक नीरजानन मंजुलं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं नीलसागर तीर मंदिर सज्जितं सुख संपदं पूर्ण कारण कार्य घोषित भेद बोधित भक्तिदं कूटवंचक चंचलाश्रित हार मंडित कौस्तुभं नौमितं पुरुषोत्तमं वरदायकं परमेश्वरं
दर्शनं नवयौवनं कलितं कलेवरधारिणं कोटिभास्करदीप्तिधूपित देवमानवदुर्लभं नन्दिघोषविहारकारण पार्थसारथिभाषिणं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम् पापपङ्किललोकदण्डितनन्दतारक चञ्चलं दासभाजन शोकनाशन खेदभेदन सौष्ठवम् हे रमावर कृष्णनागर जानकीचर निर्जरं नौमि तं पुरुषोत्तमं वरदायकं परमेश्वरम्। श्री पुरुषोत्तम देवार्पणमस्तु।